श्रीमद् रामायणे सुन्दरकाण्डे पञ्चपञ्चाशत् सर्गः। लङ्कां समस्तां सन्दीप्य लाङ्गूलाग्निं महाबलः निर्वापयामास तदा समुद्रे हरिसत्तमः। सन्दीप्यमानां विध्वस्तां त्रस्तरक्षोगणां पुरीम् अवेक्ष्य हनुमान् लङ्कां चिन्तयामास वानरः। तस्याभूत्सु महांस्त्रासः कुत्सा चात्मन्यजायत। लङ्कां प्रदहता कर्म किं स्वित्कृतमिदं मया। धन्यास्ते पुरुषश्रेष्ठा ये बुद्ध्या कोपमुत्थितं निरुन्धन्ति महात्मानो दीप्तमग्निमिवाम्बसा। क्रुद्धः पापं न कुर्यात् कः क्रुद्धो हन्यात् गुरूनपि। क्रुद्धः परुषया वाचा नरः साधून् अतिक्षिपेत्। वाच्या वाच्यं प्रकुपितो न विजानाति कर्हिचित्। नाकार्यमस्ति क्रुद्धस्य न वाच्यं विद्यते क्वचित्। यः समुत्पतितं क्रोधं क्षमयैव निरस्यति। यतो रगस्त्वचं जीर्णां स वै पुरुष उच्यते। दिगस्तु मां सुदुर्बुद्धिं निर्लज्जं पापकृत्तमम् अचिन्तयित्वा तां सीताम् अग्निदं स्वामिघातकम्। यदि दग्धा द्वियं लङ्का नूनमार्याभिजानकी। दग्धा तेन मया बद्धुः हतं कार्यमजानता। यदर्थमयमारम्भः तत्कार्यम् अवसादितं। मया हि दहता लङ्का न सीता परिरक्षिता। ईषत्कार्यमिदं कार्यं कृतमासीन् न संशयः। तस्य क्रोधाभिभूतेन मया मूलक्षयः कृतः। विनष्टा जानकी नूनं न ह्यदक्तः प्रदृश्यते। लङ्कायां कच्चिदुद्देशः सर्वा भस्मीकृता पुरी। यदि तद्विहतं कार्यं मम प्रज्ञा विपर्ययात्। इहैव प्राणसन्न्यासो ममापि ह्यद्य रोचते। किमग्नौ निपताम्यद्य आहोस्विद्पटवामुखे। शरीरमाहो सत्त्वानां दद्मि सागरवासिनां। कथं हि जीवता शक्यो मया द्रष्टुं हरीश्वरः। तौ वा पुरुषशार्दूलौ कार्यसर्वस्वघातिना। मया खलु तदेवेदं रोषदोषात् प्रदर्शितं। प्रतितं त्रिषु लोकेषु कपित्वम् अनवस्थितम्। दिगस्तु राजसंभावम् अनीशम् अनवस्थितम्। ईश्वरेणापि यत्रागात् मया सीता न रक्षिता। विनष्टायां तु सीतायां तावुभौ विनशिष्यतः। तयोर्विनाशे सुग्रीवः स बन्धुर्विनशिष्यति। एतदेव वचः श्रुत्वा भरतो भ्रातृवत्सलः धर्मात्मा सह शत्रुघ्नः कथं शक्ष्यति जीवितुम्। इक्ष्वाकुवंशे धर्मिष्ठे गते नाशमसंशयं। भविष्यन्ति प्रजाः सर्वाः शोकसन्तापपीडिताः। ददहं भाग्यरहितो लुप्तधर्मार्थसङ्ग्रहः। रोषदोषपरीतात्मा व्यक्तं लोकविनाशनः। इति चिन्तयतस्तस्य निमित्तान्युपपेदिरे। पूर्वमभ्युपलब्धानि साक्षात् पुनरचिन्तयत्। अथवा चारु सर्वाङ्गी रक्षिता स्वेन तेजसा। न नशिष्यति कल्याणी नाग्निरग्नौ प्रवर्तते। न हि धर्मात्मनस्तस्य भार्याममिततेजसः। स्वचारित्राभिगुप्तां तां स्प्रष्टुमर्हति पावकः। नूनं रामप्रभावेन वैदेह्या सुकृतेन च यन्मां दहनकर्मायं
नादहद्धव्यवाहनः त्रयाणां भरतादीनां भ्रातॄणां देवता च या रामस्य च मनः कान्ता सा कथं विनशिष्यति यद्वा दहनकर्मायं सर्वत्र प्रभुरव्ययः न मे दहति लाङ्गूलं कथमार्यां प्रदक्ष्यति पुनश्चाचिन्तयत्तत्र हनुमान् विस्मितस्तदा हिरण्यनाभस्य गिरेः जलमध्ये प्रदर्शनं तपसा सत्यवाक्येन अनन्यत्वा च भक्तरे अपि सा निर्दहेदग्निं न तामग्निप्रदक्ष्यति स तदा चिन्तयंस्तत्र देव्या धर्मपरिग्रहं शुश्राव हनुमान् वाक्यं चारणानां महात्मनाम् अहो खलु कृतं कर्म दुष्करं हि हनुमता अग्निं विसृजदाभीक्ष्णं भीमं राक्षससद्मने प्रबलायितरक्षस्त्री बालवृद्धः समाकुला जनकोलाहलात्मादा क्रन्दन्ती वा त्रिगन्धरे दग्धेयं नगरी सर्वा साट्टप्राकारतोरणा जानकी न च दग्धेति विस्मयोद्भुत एव नः इति शुश्राव हनुमान् वाचं ताममृतोपमां बभूव चास्य मनसो हर्षत्तत्कालसम्भवः सनिमित्तैश्च दृष्टार्थैः कारणैश्च महागुणैः ऋषिवाक्यैश्च हनुमान् अभवत् प्रीतमानसः ततः कपिप्राप्तमनोरथार्थः तामक्षतां राजसुतां विदित्वा प्रत्यक्षतस्तां पुनरेव दृष्ट्वा प्रतिप्रयाणाय मतिं चकार इत्यार्षे श्रीमद् रामायणे सुन्दरकाण्डे पञ्चपञ्चाशः सर्गः। श्रीहरये नमः। श्रीहरये नमः। श्रीहरये नमः। जानकीकान्तस्मरणं जय जय राम राम। आञ्जनेयमूर्ति की जय। सद्गुरुनाथ महाराज की जय।